सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। भक्तिः। काचित् दरिद्रा महिला पूर्वम् आसीत्। सा कृष्णभक्ता। तस्याः पतिः कदाचित् रोगग्रस्तः अभवत्। तत् श्रीकृष्णजन्माष्टमीदिनं। सा महिला पुत्रान् उक्तवती आसीत् यत् कृष्णजन्माष्टमीदिने विशेषभोजनं सज्जीकरिष्यामि इति। दरिद्रतायां सत्यामपि तस्याः अयं दृढविश्वासः आसीत् यत् भगवान् एव किमपि मार्गं प्रदर्शयिष्यति इति। सा आपणं गतवती। तत्र आपणिकं प्रार्थितवती पुत्राणां विशेषभोजनाय यावन्ति वस्तूनि आवश्यकानि तानि दीयन्ताम् इति। आपणिकः पृष्टवान्, भवत्याः निकटे कियत् धनमस्ति इति। महिला उक्तवती, मम पतिः रोगग्रस्तः, अतः विद्यमानमपि धनं पत्युः चिकित्सायै व्ययीकृतं मया। तस्मात् इदानीं मन्निकटे भगवत्प्रार्थनायाः ऋते अन्यत् किमपि नास्ति इति। नास्तिकः स आपणिकः परिहासपूर्वकम् उक्तवान्, भवती पत्रे प्रार्थनां विलिख्य तुलायां स्थापयतु, तद् भारतुल्यानि वस्तूनि दास्यामि अहम् इति। सा च भक्ता पूर्वमेव लिखितं पत्रं तस्य हस्ते दृढविश्वासेन संस्थाप्य उक्तवती, अस्मिन् प्रार्थना लिखिता अस्ति, रात्रौ रोगग्रस्तपत्युः पार्श्वे उपविष्टया मया एतत् लिखितमिति। पत्रे लिखितमासीत्, प्रभो, भवान् एव मम रक्षकः, जन्मोत्सवाय सर्वं भवान् एव दापयिष्यति, भवता यद्दीयते तत् मत्सदृशैः अन्यदरिद्रैः साकं ससन्तोषं खादिष्यामि इति। आपणिकः पत्रं दृष्ट्वा उपहासं कुर्वन् तत् एकस्मिन् घटे स्थापयित्वा, पश्याम, भवत्याः प्रार्थनायाः कियान् भारयति इति उक्त्वा तुलायाः अन्यस्मिन् घटे लघूनि वस्तूनि स्थापितवान्। परन्तु आश्चर्यं नाम सः घटः अधः न गतः एव, प्रार्थनापत्रमेव अधः आसीत्। आपणिकः इतोपि वस्तूनि स्थापितवान्, तथापि वस्तुसहितः घटः अधः न गतः। आपणिकः दिग्भ्रान्तिं प्राप्य उक्तवान्, किं प्रचलति इत्येव न ज्ञायते, परन्तु यथा प्रतिज्ञातं तथा मया वस्तूनि तु दीयन्ते एव इति। परन्तु सा भक्ता पुत्राणां कृते यावत् आवश्यकं तावत् एव वस्तु स्वीकृतवती। आनन्दाश्रुसहिताभ्यां नेत्राभ्यां सा आपणिकाय कृतज्ञतां समर्प्य भक्तपालकं प्रभुं स्तुतवती। आपणिकः चिन्तितवान्, किं जातं मम तुलायाः, पत्रस्य तावान् भारः कथं, यः वास्तविकः भक्तः तस्य रक्षणं प्रभुः निश्चयेन करोति इत्यत्र नास्ति संशयः इति। अनन्तरं स भगवतः परमभक्तः सञ्जातः।